नमः संस्कृताय दमयन्ति स्वयंवरः मूलपाठः +2 द्वितीयवर्षम्। बृहदश्व उवाच अथ काले शुभे प्राप्ते तिथौ पुण्ये क्षणे तथा आजुहाव महीपालान् भीमो राजा स्वयंवरे। तच्छ्रुत्वा पृथिवीपालाः सर्वे हृच्छयपीडिताः त्वरितः समुपाजग्मुर्दमयन्तीमभिप्सवः। कनकस्तम्भरुचिरं तोरणेन विराजितं बिभीषुस्ते नृपारंगं महासिंहा इवाचलं। तत्रासनेषु विविधे श्वासिनः पृथिवीच्छितः सुरभिस्रग्धरः सर्वे प्रमृष्टमणिकुण्डलाः सुकेशन्तानि चारूणि सुनासाक्षिभ्रुवाणि च मुखानि राज्यं शोभन्ते नक्षत्राणि यथा दिवि। दमयन्ती ततो रंगं प्रविवेश शुभानना मुष्णन्ति प्रभया राज्यां चक्षुंषि च मनांसि च। ततः संकीर्त्यमानेषु राज्यं नाम सुभारत ददर्श भैमी पुरुषान् पंचतुल्याकृतीनिह। यं यं हि ददृशे तेषां तं तं मेने नलं नृपं। सा चिन्तयन्ती बध्याथ तर्कयामास भाविनी कथं हि देवान् जानीयां कथं विद्यां नलं नृपम्। एवं संचिन्तयन्ती सा वैदर्भीभृशदुःखिता मनसा वचसा चैव यथा नाभिचराम्यहं। तेन सत्येन विबुधास्तमेव प्रदिशन्तु मे। यथा देवैः समे भर्ता विहितो निषधाधिपः तेन सत्येन मे देवा स्तमेव प्रदिशन्तु मे। निशम्य दमयन्त्यास्तत् करुणं प्रतिदेवितं निश्चयं परमं तथ्य मनुरागं च नैषधे। छाया द्वितीयम्लानस्रग्रजः स्वेदसमन्वितः भूमिष्ठो नैषधश्चैव निमिषेण च सूचितः। सा समीक्षतु तान् देवान् पुण्यश्लोकं च भारत नैषधं वरयामास भैमिधर्मेण पाण्डव। देवैर्महर्षिभिस्तत्र साधु साध्वीति भारत विस्मितैरितः शब्दः प्रशंसद्भिर्नलं नृपं। दमयन्तीं तु कौरव्य वीरसेनसुतो नृपः आश्वासयद् परारोहां प्रहृष्टेनन्तरात्मना। यत्त्वं भजसि कल्याणी पुमांसं देवसन्निधौ तस्मान् मां विद्धि भर्तार मेवं ते वचने रतं। यावच्च मे धरिष्यन्ति प्राणा देहे शुचिस्मिते तावत् त्वयि भविष्यामि सत्यमेतद् ब्रवीमि ते। इति दमयन्ती स्वयंवरः समाप्तः।